ऋषिपञ्चमी च करा अवश्यपूर्णश्रवणकरा श्रीविष्णुस्तुती नमाशिराब्धिवासाय नागपर्यङ्कशायिने नमः श्रीकरसंस्पृष्ट दिव्यपादाय विष्णवे नमस्ते योगनिद्राय योगान्तर्भाविताय च तर्क्षासनाय देवाय गोविन्दाय नमो नमः नमाक्षिराब्धिकल्लस्पृष्टमात्राय शार्गिने नमो रविन्दपादाय पद्मनाभाय विष्णवे भक्तार्चितसुपादाय नमो योगप्रियाय वै शुभङ्गाय सुनेत्राय माधवाय नमो नमः सुकेशाय सुनेत्राय सुललाटाय चक्रिणे सुवक्त्राय सुकर्णाय श्रीधराय नमो नमः सुवक्षसे सुनाभाय पद्मनाभाय वै नमः सुभ्रुवे चारुदेहाय चारुदन्ताय शाङ्गिने चारुजङ्घाय दिव्याय केशवाय नमो नमः सुनखाय सुशान्ताय सुविद्याय गदावृते धर्मप्रियाय देवाय वामनाय नमो नमः अशुरघ्नाय चोक्राय रक्षोघ्नाय नमो नमः देवानामार्तिनाशाय भीमकर्मकृते नमः नमस्ते लोकनाथाय रावणान्तकृते नमः